स्वमंजं विष्णुसंभो प्रियं सुदं विप्रप्रसादनिरतं शास्तारं प्रणमाम्यहम् भक्तमातङ्गगमनं कारुण्यामृतपूरितं सर्वविघ्नाहनं देवं शास्तारं प्रणमाम्यहम् अस्मत्कुलेश्वरं देवम् अस्मत्शत्रुविनाशनम् अस्मदिष्टप्रदातारं शास्तारं प्रणमाम्यहम् पाण्ड्येषु वंशतिलकं केरळे केळिविग्रहम् आत्मक्षाणपरं देवं शास्तारं प्रणमाम्यहम् पंचरत्नाख्यमेतद्यो नित्यस्तोत्रपटे नरः तस्य प्रसन्नो भगवान् शास्ता वसति मानसे त्र्यम्बकपुराधीशं गणाधिपसमन्वितं गजारूढमहं वन्दे शास्तारं कुलदैवतम् यस्वधन्वर्धतिर्माता पितरुद्रो विषभक्तमः त्वं शास्तारं वन्दे महावैद्यं दयानिधम् अरुणोदय संकाशं नीलकुण्डलधारिणं नीलाम्बरधरं देवं वन्देऽहं ब्रह्मनन्दनं पापबाणं वामहस्ते लौभ्यनेत्रं च दक्षिणे विलसत्कुण्डलधरं देवं वन्देऽहं विष्णुनन्दनं व्याघ्रारूढं रक्तनेत्रं स्वर्णमाला विभूषणं वीरभट्टधरं घोरं वन्देऽहं शम्भुनन्दनं किङ्किण्योऽभ्यानभूतेशं पूर्णचन्द्रनिभारणं किरातरूपशास्तारं वन्देऽहं पाण्ड्यनन्दनं भूतवेतालसंसेव्यं काञ्चनाद्रिनिवासिनं मणिकण्ठमिधिख्यातं वन्देऽहं शक्तिनन्दनं श्रीहरिपुत्रं देवं श्रीहरिशङ्करात्मजं शबरिगिरीश्वरं देवं नमामि भूतनायकं जगत्प्रियं जगन्नाथं जगदानन्ददायकं जगदीशं कृपापूर्णं नमामि मोहिनीसुतं भूतेशं तारकब्रह्मं गिरीशं गिरिजात्मजं परमेशात्मजं देवं नमामि पापनाशनं जनार्दनसुतं देवं वानवेशं मनोहरं वनवासप्रियं देवं नमामि जगदीश्वरं आननेत्रसुतं देवं कलिदोषविनाशनं बालरूपं लोकनाथं नमामि शबरीश्वरं जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तपोरिं सर्वभावग्नं प्रणतोऽस्मि दिवाकरं धनशङ्करतुषाराभं क्षीरोदार्णवसम्भवं नमामि सजनं सोमं शम्भोर्मकुटभूषणं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् प्रियङ्गुकणिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् देवीनां च ऋषीणां च गुरुकाञ्चन सन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं मुकुन्दं राराभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्रं नमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरं अर्धकायं महावीरं चन्द्रोदित्य विमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् संकासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् आदित्याय च सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः श्रीभूतनाथ सदानन्द सर्वभूतदयापरा रक्ष रक्ष महाबाहो शास्त्रेस्तुभ्यं नमो नमः स्वामी शरणमय्यप्प अय्यप्प देव शरणं तवैव स्वामिन्ममैव शबरिगिरिवासनाथ अय्यप्प हे शरणमिच्छते घोषयन्तो रक्षास्त्वयाये सततं वयमार्तबन्धो स्वामिये शरणमय्यप्प श्री पूर्णपुष्कलाम्बा समेत श्री हरिहरपुत्र धर्मशास्त्रे नमः अनन्तकोटि दक्षिण नमस्कार समर्पयामि स्वामी शरणमय्यप्प स्वामी शरणमय्यप्प स्वामी शरणमय्यप्प
శాంతగిరి శిఖరముపై స్వర్ణ మందిరమున దేవతలచే పూజలు అందుకుంటూ ఈ భూమియల్లయు కాపాడుచున్నట్టే ఓ తారక బ్రహ్మమా, మేము జ్ఞానంతో గాని అజ్ఞానంతో గాని తెలిసి గాని తెలియక గాని చేయు సకల తప్పు ఒప్పులను దయతో క్షమించి మన్నించి మాకు మీ దర్శన భాగ్యము కల్పించి ఆయుర ఆరోగ్య ఐశ్వర్యములను సకల భాగ్యములను ప్రసాదించవలనని మనసారా ప్రార్థిస్తున్నాము. సత్యమగు అష్టాదశ సోపానములపై షణ్ముద్రధారిగా వెలసి ఉండి కాశీ రామేశ్వరము పాండ్య కేరళ మలయాళ ఆంధ్రదేశములను ఏకఛత్రాధిపత్యమున పరిపాలించుచున్నట్టే ఓం శ్రీం హరిహర సుతం ఆనంద చిత్తం అయ్యన్ అయ్యప్ప స్వామి నీ పాదార విందములే మాకు శరణం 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 శరణం